प्रीतिलता इदन्न मम भावेनानेन मानवास्युर्मण्डिताः प्रेमगङ्गायां निशन्ना वन्दनां कुर्मो वयं नाथ करुणानन्दकरुणां पालय जगति त्वं यच्चरूपप्रभो समेक्षा भावनं भोज्वल्यतां श्यामचलकपटादिहीना ॐ कविराचार्यादित्य परमेश्वर प्रजापतिरनन्दश्च परमात्मा पितामह दयालुर्दिव्याकाशो न्यायकारी ब्रह्मा ब्रह्ममहादेवः सविता सत्य ईश्वरः शुक्र शुद्ध खमानन्दः शिव शक्ति शनैश्वरः शङ्कर शेष आत्मा च प्राणा प्राज्ञा सरस्वती मातरिष्वाच माता च मनुर्भूमिरुक्रमः वायुरुद्रो यमो यज्ञो वरुण श्रीविराड्वसु अग्निरत्ता तथा द्वैतं मनादिर्निर्गुणप्रियः सगुणा सत्सुपर्णश्चाभ्यन्तर्यामी बुधस्तथा चन्द्रचिन्मित्रमाप्तश्च गरुत्मान् सर्वशक्तिमान् स्वयंभूर्भगवान् होता पुरुषः प्रपितामहः अक्षरस्तैजसो बन्धु देवादेवी निरञ्जनः नित्यो नारायणः सूर्यः विश्वो विश्वम्भरः पिता कालाग्निरन्नादः इन्द्रगणपतिर्गुरुः अन्नं ज्ञानं जलं राहुः कूटस्थ पृथिवीश्वरः सर्वपूर्वो जगत्कर्ता मुक्तलक्ष्मीश्च मङ्गलं बुद्धो हिरण्यगर्भोऽयं कुबेरकेतुरर्यमा अचिन्त्यो धर्मराजश्च निराकारस्तथैव च विष्णुर्विश्वेश्वरश्चैव कीर्त्यते यं जगत्प्रभुः प्रोक्तमेतत्प्रभोर्नाम्नामष्टोत्तरशतं पुनः कीर्तयन् स्मरणं कुर्वन्नेभिर्ध्यायन् तथैव च भगवन्तं जगन्मूर्तिं भक्तिमुक्तिप्रदं प्रभुं मनः शुद्धिमवाप्नोति लभते च